ॐ शं शनिश्चराय नमः शनिस्तोत्र नमः कृष्णाय नीलाय क्षितिकण्ठनिभाय च नमः कालाग्निरूपाय कृतान्ताय च वै नमः नमो निर्मांसदेहाय दीर्घश्मश्रुजटाय च नमो विशालनेत्राय शुष्कोदरभयाकृते नम पुष्कलगात्राय स्थूलरोग्ने तवै नमः नमो दीर्घाय शुष्काय कालदंश्च नमस्तुते नमस्ते कोटराक्षाय दुर्निरीक्षाय वै नमः नमो घोराय रौद्राय भीषणाय कपालिने नमस्ते सर्वभक्षाय बलिमुख नमस्तु ते सूर्यपुत्र नमस्तेस्तु भास्करेभयदाय च अधदृष्टे नमस्तेस्तु संवर्तक नमस्तु ते नमो मन्दगते तुभ्यं निशिशाय नमस्तु ते तपसादग्धदेहाय नित्यं योगरताय च नमो नित्यं क्षुधार्ताय नतृप्ताय च वै नमः ज्ञानचक्षुर्नमस्तेष्टुर् कश्यपात्मजसू न वे पुष्टो ददासि वैराज्यं जं जं तत्क्षणात् देवासुरमनुष्याश्च सिद्धविद्यातरोरगा त्वया विलोकिता सर्वैः नाशं यान्ति समूलता प्रसाद कुरु मे सौरे वारदो भवभास्करे एवं स्तुतः सदा सौरिर्ग्रहराजो महाबलः